भास्कराचार्यविरचिता लीलावती प्रथमखण्डः परिभाषाप्रकरणं प्रीतिं भक्तजनस्य यो जनयते विघ्नं विनिघ्नं स्मृतः तं वृन्दारकवृन्दवन्दितपदं नत्वा मतङ्गाननं पाटीं सद्गणितस्य वच्मि चतुरप्रीतिप्रदां प्रस्फुटां संक्षिप्ताक्षरकोमलामलपदैर्लालित्य लीलावतीं वराटकानां दशकद्वयं यत् साकाकिणीताश्चपणश्च तस्रः ते षोडशद्रह्म इहावगम्य द्रह्मैः तथा षोडशभिश्च निष्कः तुल्यायवाभ्यां कथिता त्रिगुञ्जा वल्लस्त्रिगुञ्जोद्धरणञ्च तेष्टौ गद्याणकस्तद्वयमिन्द्रतुल्यैर्वल्लैस्तथैकोद्धटकः प्रदिष्टः दशार्धगुञ्जं प्रवदन्ति माशं माशाह्वयैः षोडशभिश्च कर्षं कर्षैश्चतुर्भिश्च फलन्तुलाज्ञाः कर्षं सुवर्णस्य सुवर्णसंज्ञं यवोदरैरङ्गुलमष्टसङ्ख्यैः हस्तोऽङ्गुलैः षड्गुणितैश्चतुर्भिः हस्तैश्चतुर्भिर्भवतीह दण्डः क्रोशस्सहस्रद्युतयेन तेषां स्याद्योजनं क्रोशचतुष्टयेन तथा कराणां दशकेन वंशः निवर्तनं विंशतिवंशसङ्ख्यैः क्षेत्रं चतुर्भिश्च भुजैर्निबद्धं हस्तोन्मितैर्विस्तृतिदैर्ह्यपिण्डे यद्वादशास्त्रं घनहस्तसंज्ञं धान्यादिके यद्घनहस्तमानं शास्त्रोदितामाङ्गदखारिकासा द्रोणस्सुखार्या खलु षोडशांशः स्यादाढको द्रोणचतुर्थभागः प्रस्थश्चतुर्थांश इहाढकस्य प्रस्थाङ्घ्रिराद्यैः कुडवः प्रदिष्टः शेषाः कालादिपरिभाषा लोकतः प्रसिद्धया ज्ञेयाः परिकर्माष्टकम् लीलागललुल्लोलकालव्यालविलासिने गणेशाय नमो नीलकमलामलकान्तये एकदशशतसहस्रायुतलक्षप्रयुतकोटयः क्रमशः अर्बुदमब्जं खर्वनिखर्वमहापद्मशङ्कवस्तस्मात् जलधिश्चान्त्यं मध्यं परार्धमिति दशगुणोत्तराः संज्ञाः सङ्ख्यायाः स्थानानां व्यवहारार्थं कृताः पूर्वैः कार्यः क्रमादुत्क्रमतोऽथवाङ्कयोगो यथा स्थानकमन्तरं वा अये बाले लीलावतिमतिमति ब्रूहि सहितान् द्विपञ्चद्वात्रिंशत्त्रिनवतिशताष्टादश शतोपेतानेतानयुतवियुतांश्चापि वद मे यदि व्यक्ते युक्तिव्यवकलनमार्गे सुकुशला गुण्यान्त्यमङ्कं गुणकेन हन्यात् उत्सारितेनैवमुपान्तिमादीन् गुण्यस्वधोधो गुणखण्डतुल्यस्तैखण्डकैः सङ्गुणितो युतो वा भक्तो गुणशुध्यति येन तेन लब्ध्या च गुण्यो गुणितः फलं वा द्विधा भवेद्रूपविभाग एवं स्थानैः पृथग्वा गुणितः समेतः इष्टो न युक्तेन गुणेन निघ्नो भीष्टर्घ्नगुण्यान्वितवर्जितो वा बाले बालकुरङ्गलोलनयने लीलावति प्रोच्यतां पञ्चत्रेकमितादिवाकरगुणः अङ्काः कतिस्युर्यदि रूपस्थानविभागखण्डगुणने कल्यासि कल्याणिने छिन्नास्तेन गुणेन ते च गुणिता जाताः कतिस्युर्वद भाज्याधरश्रुध्यति यद्गुणस्याद् अन्त्यात् फलं तत् खलु भागहारे समेन केनाप्यपवर्त्यहारो भाज्यौ भजेद्वा सति सम्भवेतु समद्विघातः कृतिरुच्यतेऽथो स्थाप्योऽन्त्यवर्गो द्विगुणान्त्यनिघ्नाः स्वस्वोपरिष्टाच्च तथा परेङ्कास्तक्त्वान्त्यमुत्सार्य पुनश्च राशिं खण्डद्वयस्याभिहतिर्जुनिघ्नि तत्खण्डवर्गैकयुता कृतिर्वा इष्टो न युग्राशिवदः कृतिः स्याद् इष्टस्य वर्गेण समन्वितो वा सखेन मानाञ्च चतुर्दशानां ब्रूहि त्रिहीनस्य शतत्रयस्य पञ्चोत्तरस्याप्ययुतस्य वर्गं
जानासि चेद्वर्गविधानमार्गं त्यक्त्वान्त्याद्विषमात् कृतिं द्विगुणयेन्मूलं समेतद्धृते त्यक्त्वा लब्धकृतिं तदाद्यविषमात् लब्धं द्विनिघ्नन्यसेत् पंक्त्यां पंक्तिहृते समेन्यविषमात् त्यक्त्वाप्तवर्गं फलं पंक्त्यां तद्विगुणन्यसेदिति मुहुर्पङ्क्तेर्दलं स्यात्पदम् मूलं चतुर्णां च तथा नवानां पूर्वं कृतानां च सखे कृतीनां पृथक् पृथक् वर्गपदानि विद्धि बुद्धेर्विवृद्धिर्यदि तेऽत्र जाता समत्रिघातश्च घनः प्रतिष्ठः साप्यो घनोऽन्त्यश्च ततोऽन्त्यवर्गः आदित्रिनिघ्नः सत आदिवर्गः त्रन्त्याहतोऽथादिघ्नश्च सर्वे स्थानान्तरत्वेन युता घनः स्यात् प्रकल्प्य तत्खण्डयुगन्ततोऽन्त्यम् एवं मुहुर्वर्गघनप्रसिद्धौ आद्याङ्कतो वा विधिरेशकार्यः खण्डाभ्यां वाहतो राशिः त्रिघ्नः खण्डघनैक्ययुक् वर्गमूलघनस्वघनो वर्गराशेर्घनो भवेत् नवघनं त्रिघनस्य घनं तथा कथय पञ्चघनस्य घनं च मे घनपदं च ततोऽपि घनात् सखे यदि घने त्रिघना भवतो मतिः आद्यं घनस्थानमथा घने द्वे पुनस्तथान्त्याद् घनतो विशोध्य घनं पृथक् सम्पदमस्य कृत्या त्रिज्ञा तदाद्यं विभजेत् फलन्तु पंक्त्यान्यसेत् तत्कृतिमन्त्यनिघ्नीं त्रिघ्नीं त्यजेत् तत्प्रथमात् फलस्य घनं तदाद्याद् घनमूलमेवं पंक्तिर्भवेदेव मतः पुनश्च भिन्नपरिकर्माष्टकम् अन्योन्यहाराभिहतौ हरांशौ राश्यो समच्छेदविधानमेवं मिथौ हराभ्यामपवर्तिताभ्यां यद्वा हरांशौ सुधिया त्रिगुण्यौ रूपत्रयं पञ्चलवस्त्रिभागः योगार्थमेतान् वदतुल्यहारान् त्रिषष्टिभागश्च चतुर्दशांशः समच्छिदौ मित्रवियोजनार्थं लवालवघ्नाश्च हराहरघ्नाः भागप्रभागेषु सवर्णनं स्यात् द्रह्मार्धत्रिलवद्वयस्य सुमते पादत्रयं यद्भवेत् तत्पञ्चांशकषोडशांशचरणः सम्प्रार्थितेनार्थिने दत्तो येन वराटकाः कतिकदर्येणार्पितास्तेन मे ब्रूहि त्वं यदि वेत्सि वत्सगणिते जातिं प्रभागाभिधाम् छेदघनरूपेषु लवाधनरणम् एकस्य भागा अधिको न काश्चेत् स्वांशाधिको नः खलु यत्र तत्र भागानुबन्धे च लवापवाहे तलस्सहारेण हरन्निहन्यात् स्वांशाधिको नेन तु तेन भागान् सांघ्रिद्वयं त्रयं व्यङ्घ्री कीदृग्ब्रूहि सवर्णितं जानास्संशानुबन्धं चेत् तथा भागापवाहनम् अङ्घ्रिस्वत्रंशयुक्तः स निजदलयुतः कीदृशः कीदृशौ द्वौ त्रंशौ स्वाष्टांशहीनौ तदनुविरहितौ तौ त्रिभिः सप्तभागैः अर्धं स्वाष्टांशहीनं नवभिरथयुतं सप्तमांशैः स्वकीयैः कीदृक् स्यात् ब्रूहि वेत्सि त्वमिह यदि सखेंशानुबन्धापवाहौ योगोऽन्तरं तुल्यहरांशकानां कल्प्यो हरो रूपमहारराशेः पञ्चांशपादत्रिलवार्धषष्ठान् एकीकृतान् ब्रूहि सखे ममैतान् एभिश्च भागैरथवर्जितानां किं स्यात् त्रयाणां कथयाशु शेषम् अंशाहतिश्चेदवधेन भक्ता लब्धं विभिन्ने गुणने फलं स्यात् सत्रंशरूपद्वितयेन निघ्नौ स सप्तमांशद्वितयं भवेत् किम् अर्धं त्रिभागेन हतं च विद्धि दक्षोऽसि भिन्ने गुणना विधौ चेत् छेदं लवं च परिवर्त्य हरस्य शेषाः कार्योऽथ भागहरणे गुणना विधिश्च सत्रंशरूपद्वितयेन पञ्चत्रंशेन षष्ठं वद मे विभज्य गर्भीयगर्भाग्रसतीक्ष्णबुद्धिश्चेदस्ति ते भिन्नऋतौ समर्था वर्गे कृती घनविधौ तु घनौ विधेयौ हारांशयोरथपदे च पदप्रसिद्धे सारत्रयाणां कथयाशु वर्गं वर्गात् ततो वर्गपदं च मित्र
घनं च मूलं च घनात् ततोऽपि जानासि चेद्वर्गघनौ विभिन्नौ। शून्यपरिकर्म योगे खङ्क्षेपसमं वर्गादौ खङ्खभाजितो राशिः खहरस्यात् खगुणः खं खगुणश्चिन्त्यश्च शेषविधौ शून्ये गुणके जाते खंहारश्चेत् पुनस्तदा राशिः अविकृत एव ज्ञेयः तथैव खेनो नितश्च युतः खं पञ्चयुग्भवति किं वदखस्य वर्गं मूलं घनं घनपदं खगुणाश्च पञ्च खेनो धृता दशचकः खगुणो निजार्धो युक्तस्त्रिभिश्च गुणितः खरदस्त्रिषष्टिः। प्रकीर्णकं व्यस्तविधिः छेदं गुणं गुणं छेदं वर्गं मूलं पदं कृतिं ऋणं स्वं स्वं ऋणं कुर्यादृश्ये राशिप्रसिद्धये अथ स्वांशाधिको नेतुलवाढ्यो नो हरो हरः अंशस्वविकृतस्तत्र विलोमे शेषमुक्तवत् यस्त्रिघ्नस्त्रिभिरन्वितः स्वचरणैर्भक्तस्ततः सप्तभिः स्वत्रंशेन विवर्जितस्वगुणितो हीनो द्विपञ्चाशता तन्मूलेषु युते ऋते च दशभिः जातं द्वयं ब्रूहितं राशिं वेत्सि चञ्चलाक्षि विमलां बाले विलोमक्रियाम्। इष्टकर्म उद्देशकालापवदिष्टराशिः क्षुण्णो हृदांशैरहितो युतो वा इष्टाहतं दृष्टमनेन भक्तं राशिर्भवेत् प्रोक्तमिति इष्टकर्म। पञ्चघ्नः स्वत्रिभागो नो दशभक्तः समन्वितः राशेस्त्रंशार्धपादैः स्यात् को राशिर्द्विगुणसप्ततिः अमलकमलराशे स्त्रंशपञ्चांशषष्ठैः त्रिनयनहरिसूर्या येन तूर्येण चार्या गुरुपदमदषड्भिः पूजितंशेषु पद्मैः सकलकमलसङ्ख्यां क्षिप्रमाख्याहितस्य स्वार्धं प्रादात् प्रयागेन वलवयुगलयोपशेषाच्च काश्यां शेषाङ्घ्रिं शुल्कहेतुः पथि दशमलवान् षट्च शेषाद्गयायां शिष्टानिष्कृत्य षष्ठिर्निजगृहमनया तीर्थपान्थः प्रयातः तस्य द्रव्यप्रमाणं वद यदि भवता शेषजातिः श्रुता स्यात्। पञ्चांशोऽलिकुलात् कदम्बमगमत्रंशशिलीन्ध्रन्तयोर्विश्लेषस्त्रिगुणो मृगाक्षिकुटजन्दोलायमानो परः कान्ते केतकमालती परिमलप्राप्तैककालप्रिया दूताहूतैतस्ततो भ्रमदिखे भृङ्गोलिसङ्ख्यां वद। सङ्क्रमणं विषमकर्म च योगोऽन्तरेणो नयुतोऽर्थितस्तौ राशी स्मृतौ सङ्क्रमणाख्यमेतत् ययोर्योगः शतंसैकं वियोगः पञ्चविंशतिः तौ राशिवदमे वत्सवेति सङ्क्रमणं यदि वर्गान्तरं राशिवियोगभक्तं योगस्ततः प्रोक्तवदेव राशिः राश्योर्योर्वियोगोष्टौ तत्कृत्योश्च चतुश्चति विवरं ब्रूहितौ राशि शीघ्रं गणितकोविदो। वर्गकर्म इष्टकृतिरष्टगुणिता वेकादलिता विभाजितेष्टेन एकस्यादस्य कृतिर्दलिता सैका परो राशिः रूपं द्विगुणेश्चरुतं श्रेष्ठं प्रथमोऽथवा परो रूपं कृतिदिव्यके वर्गौ स्याताययोर्राश्योः राश्योरेयोः कृतिवियोगयुतिर्निरेके मूलप्रदे प्रवदतौ मम मित्र यत्र क्लिश्यन्ति बीजगणिते पटवोऽपि मूढाः षोडोक्तबीजगणितं परिभावयन्तः इष्टस्य वर्गवर्गौ घनश्च तावष्टसङ्गुणौ प्रथमः सैको राशिः स्यातामेवं व्यक्तेऽथवा व्यक्ते पाटिसूत्रोपमं बीजं गूढमित्यवभासते नास्ति गूढममूढानां नैव षोढेत्यनेकधा अस्ति त्रैराशिकं पाटी बीजं च विमला मतिः किमज्ञातं सुबुद्धीनामतो मन्दार्थमुच्यते। गुणकर्म गुणघ्नमूलो नयुतस्य राशेर्दृष्टस्य युक्तस्य गुणार्धकृत्या मूलं गुणार्धेन युतं विहीनं वर्गीकृतं प्रष्टुरभीष्टराशिः यदा लवैश्यो नयुतस्य राशिः एकेन भागो नयुतेन भक्त्वा दृश्यं तथा मूलगुणं च ताभ्यां साध्यस्ततः प्रोक्तवदेव राशिः।
बाले मरालकुलमूलदलानि सप्त तीरे विलासभरमन्थरगाण्यपश्यं कूर्वच्च केलिकलहं कलहंसयुग्मं शेषञ्जले वदमरालकुलप्रमाणं स्वपदैर्नवभिर्युक्तः स्याच्चत्वारिंशताधिकं शतं द्वादशकं विद्वन् कस्य राशिर्निगद्यताम् यातं हंसकुलस्य मूलदशकं मेघागमे मानसं प्रोड्डीयस्थलपद्मिनीवनमगातष्टांशकोऽम्भस्तटात् बाले बालमृणालशालिनि जले केलिक्रियालालसं दृष्टं हंसयुगत्रयं च सकलान् यूथस्य संख्यां वद पार्थः कर्णवधाय मार्गणगणं क्रुद्धोरणे सन्दधेत् तस्यार्धेन निवार्य तच्छरगणं मूलैश्चतुर्भिर्हयान् शल्यं षड्भिरथेषु विस्त्रिभिरपि छत्रन्ध्वजङ्कारमुखं चिच्छेदास्य शिरः शरेण कथिते यानर्जुनः सन्दधेत् अलिकुलदलमूलं मालतैयातमष्टौ निखिलनवमभागाश्चालिनी भृङ्गमेकं निशिपरिमललुब्धं पद्ममध्ये निरुद्धं प्रतिरणतिरणन्तं ब्रूहि कान्तेलिसङ्ख्याम् यो राशिरष्टादशभिः समूलैर्राशित्रिभागेन समन्वितश्च जातं शतद्वादशकन्तमाशु जानीहि पाट्यां पटुतासि ते चेत् त्रैराशिकादिः प्रमाणमिच्छा च समानजातिः आद्यन्तयोस्तः फलमन्यजातिः मध्ये तदिच्छा हतमाद्यहृत् स्यात् इच्छाफलं व्यस्तविधिर्विलोमे कुङ्कुमस्य सदलं फलद्वयं निष्कसप्तमलवैस्त्रिभिर्यदि प्राप्यते सपदि मे वणिगवर ब्रूहि निष्कनवकेन तत्कियत् प्रकृष्टकर्पूरफलत्रिषष्ट्या चिल्लभ्यते निष्कचतुष्कयुक्तं शतं तदा द्वादशभिः सपादैः फलैः किमाचक्ष्वसखे विचिन्त्य द्रह्मद्वयेन शाष्टांशा शालितण्डुलखारिका लभ्या चेत्पणसप्तत्या तत्किं सपदि कथ्यताम् इच्छावृद्धौ फले ह्रासः ह्रासे वृद्धिः फलस्य तु व्यस्तं त्रैराशिकं तत्र ज्ञेयं गणितकोविदैः जीवानां वयसो मौल्ये तौल्ये वर्णस्य हैमने भागहारे च राशीनां व्यस्तत्रैराशिकं भवेत् प्राप्नोति चेत् षोडशवत्सरा स्त्री द्वात्रं शतं विंशतिवत्सरा किं विदुर्वहो निष्किचतुष्कमुक्षा प्राप्नोति दुष्षट्कवहस्तदा का